पल बदल रही है दुनिया। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। मोकामा स्थलस्य दुलारचंद हत्या प्रकरणे आरक्षिबलानां कार्याचरणम्। जदयू इत्येतस्य दलस्य प्रत्याशिः अनन्तसिंहः अथ अन्ये अपि संलिप्ताः निगडिताः। निर्वाचनायोगेन अपि कृतं कार्याचरणं। चतुर्णाम् अधिकारिणां विरोधे कार्याचरणमेतत्। बिहार राज्ये निर्वाचन प्रचारः चरमस्तरं स्पृशति। प्रधानमन्त्रिणः नरेन्द्र मोदिनः आरा नवादा स्थलयोः जनसभायोजन कार्यक्रमः। पटना नगरे असौ कुर्यात् मार्गीयं प्रचारम्। तत्रैव राहुल गान्धी अपि अद्य बेगूसराय खगड़िया क्षेत्रयोः निर्वाचन प्रचारं समाचरेत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य त्रिदिनात्मिकीं यात्रामुद्दिश्य उत्तराखण्डराज्ये गच्छति। हरिद्वारस्थले पतञ्जलि विश्वविद्यालयस्य दीक्षान्त समारोहे असौ भवेत् अद्य उपस्थिता। इसरो इत्येतत् संघटनं पुनः एकवारम् इतिहासरचनार्थं सज्जम्। भारतेन सर्वाधिक भारयुतस्य उपग्रहस्य CMS-03 इत्येतस्य अद्य कुर्यात् प्रक्षेपणम्। अन्ते तावत् ब्रिटेन देशे कैम्ब्रिजशायर इत्यत्र रेलयाने सञ्जाते लवित्रपरे आक्रमणे अनेके जनाः व्रणिताः। आरक्षिबलेन सन्दिग्धं जनद्वयं निगडितं। रेलसेवा तावत् बाधितं गता। क्रीडावार्तायां महिला क्रिकेट दलम् अद्य प्राप्नुयात् विश्वविजेतुः नवं कीर्तिमानम्। विश्वकप इत्येतस्यां निर्णायक स्पर्धायां भारत दक्षिणाफ्रीका दलमध्ये भवेत् स्पर्धा। साम्प्रतं वार्ताः विस्तरेण। बिहार राज्यस्य मोकामा स्थले जनसुराज दलीय समर्थकस्य दुलारचंद यादवस्य हत्या प्रकरणे आरक्षिबलेन संलिप्तं जनत्रयं निगडितम्। एतदनु मोकामातः जदयू इत्येतस्य दलस्य प्रत्याशिः अनन्तसिंहः अथ अन्यमपि जनद्वयम् आरक्षिबलेन निगडिताः। पटनानगरस्य वरीयारक्ष्यधीक्षकः कार्तिकेयः शर्मा उक्तवान् यत् दुलारचंद यादवस्य हत्या प्रकरणे अनन्तसिंहः निगडितः अस्ति। हत्यासम्बद्धे तेन सह परिपृच्छा समाचरति। अवधेयं यत् मोकामा विधानसभासनात् जदयू इत्येतस्य दलस्य प्रत्याशिः अनन्तसिंहस्य समर्थकानाम् अथ जनसुराजस्य कार्यकर्तॄणां मध्ये जाते संघर्षे दुलारचन्दस्य हत्या जाता आसीत्। प्रकरणे अनन्तसिंहं समेत्य अन्येषां विरोधे अपि प्राथमिकी पञ्जीकृतं गता अस्ति। तत्रैव निर्वाचनायोगेन अपि दुलारचंद हत्या प्रकरणे कार्याचरणं कुर्वता पटनानगरस्य ग्रामीणाधिकारिणं समेत्य 4 अधिकारिणः स्थानान्तरिताः। अत्र क्रमे निर्वाचनायोगेन उपविभागीयारक्ष्यधिकारिणः अपि निलम्बनस्य अपि आदेशः प्रदत्तः अस्ति। बिहार राज्ये निर्वाचन प्रचारः सजवं जायमानः अस्ति। प्रचारक्रमे प्रधानमन्त्री नरेन्द्र मोदी अद्य बिहार राज्ये जनसभाद्वयं सम्बोधयेत्। प्रधानमन्त्रिणः प्रथमा जनसभा मध्याह्ने 1:30 आरास्थले समायोजिता स्यात्। तत्रैव प्रधानमन्त्रिणः द्वितीया प्रचारसभा प्रायः 3:30 नवादास्थले समाचरिता स्यात्। तावत् अद्यैव सायंकाले पटनानगरम् उपेत्य प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रकवेः रामधारी सिंह दिनकरवर्यस्य प्रतिमायां पुष्पाञ्जलिम् अर्पयेत्। ततः परं च असौ राष्ट्रियजनतान्त्रिक संयुति समर्थने पटनानगरे एकं भव्यं मार्गीयं प्रचारमपि कुर्यात्। तत्रैव बिहार विधानसभायाः निर्वाचनम् अभिलक्ष्य भाजपा इत्येतस्य दलस्य वरिष्ठनेता अथ केन्द्रीय गृहमन्त्री अमित शाहः अपि अद्य मुजफ्फरपुर वैशालीनगरयोः जनसभाः सम्बोधयेत्। तत्रैव एनडीए इत्येतस्य दलस्य नेतृषु लोकजनशक्ति पार्टी इत्येतस्य दलस्य नेता चिराग पासवानः अद्य महाराष्ट्रराज्यस्य मुख्यमन्त्रिणा देवेन्द्र फडणवीस इत्येतेन समं कुडनी इत्यत्र जनसभाः सम्बोधयेत्।
एनडीए इत्येतेन दलेन सहैव महासंयुतेः दलानि अपि नैर्वाचनिकप्रचाराभियानेषु संलग्नानि सन्ति। तावत् एतस्मिन् क्रमे विपक्षस्य नेता राहुल गान्धी बेगूसराय खगड़िया क्षेत्रयोः मार्गीयं प्रचाराभियानद्वयं कुर्यात्। अपरत्र तेजस्वी यादवः मुंगेर, पटना, वैशाली, सारण नगरेषु जनसभाः सम्बोधयेत्। प्रधानमंत्री नरेंद्र मोदी गतदिने छत्तीसगढ़ राज्यस्य स्थापनायाः 25-वर्षसम्पूर्त्यवसरे छत्तीसगढ़ विधानसभायाः नवीनभवनस्य उद्घाटनं विहितवान्। इदं हि नूतनं भवनं हरितोर्जावधारणानुगुणं निर्मितम् अस्ति, यद्धि पूर्णरूपेण सौरोर्जया एव सञ्चालितं भविष्यति। एतेन सहैव हरितोर्जावधारणानुगुणं निर्मितम् एतद् भवनं वर्षाजलसञ्चयनप्रणाल्या सुसज्जितमपि अस्ति। प्रधानमन्त्री आशां प्रकटितवान् यत् विधानसभायाः एतद्धि नवं भवनम् आगामिषु दशकेषु नीतिनियति नीतिकारिणां केन्द्रत्वेन कार्यं करिष्यति इति। इतः प्राक् प्रधानमन्त्री नरेंद्र मोदी गतदिने रायपुरे स्थिते ब्रह्माकुमारी इत्येतस्य संस्थाने निर्मितस्य शान्तिशिखरस्य उद्घाटनं कृतवान्। एतत् हि शान्तिशिखरम् आध्यात्मिकशिक्षायाः, शान्तेः अथ ध्यानस्य आधुनिकं केन्द्रमस्ति। अत्रावसरे प्रधानमन्त्री मोदी उक्तवान् यत् विकसितभारतस्य यात्रायां ब्रह्माकुमारी सन्निभानां संस्थानां महत्वपूर्णा भूमिका अस्ति। आपका पहला संबोधन ही ओम शांति। ओम अर्थात ब्रह्म और संपूर्ण ब्रह्मांड, शांति अर्थात शांति की कामना। और इसलिए ब्रह्मा कुमारी के विचारों का हर किसी के अंतर्मन पर इतना प्रभाव पड़ता है। साथियों, ये भारत की आध्यात्मिक चेतना का प्रकट रूप है, क्योंकि हम वो हैं जो जीव में शिव को देखते हैं। हम वो हैं जो स्व का विस्तार सर्वस्व तक करते रहते हैं। हमारे यहां हर धार्मिक अनुष्ठान जिस उद्घोष के साथ पूरा होता है, वो उद्घोष है विश्व का कल्याण हो। जो उद्घोष है प्राणियों में सद्भाव हो। ऐसी उदार सोच, ऐसा उदार चिंतन, विश्व कल्याण की भावना का आस्था से ऐसा सहज संगम, ये हमारी सभ्यता, हमारी परंपरा का सहज स्वभाव है। तत्रैव प्रधानमन्त्री नरेंद्र मोदी छत्तीसगढ़ राज्यस्य स्वीय यात्रावधौ गतदिने नवारायपुरे वीरभटस्य वीरनारायण सिंह स्मारकस्य अथ जनजातीय स्वतन्त्रता सेनानी संग्रहालयस्य उद्घाटनमपि कृतवान्। अयं संग्रहालयः जनजातीय समुदायानां वीरगाथायाः, बलिदानस्य अथ देशभक्तेः न्यासाय समर्पितः अस्ति। अनुक्रमं तावत् प्रधानमन्त्री स्मारकस्थले वीरनारायणसिंहस्य अश्वारूढ प्रतिमायाः अनावरणमपि कृतवान्। अत्र क्रमे प्रधानमन्त्री स्वतन्त्रता सेनानीनां सम्मानने संग्रहालयस्य अस्य अध्यन्तर्जालस्य अथ आदिशौर्य इत्याख्यस्य पुस्तकस्य अध्यन्तर्जाल संस्करणस्यापि शुभारम्भं कृतवान्। प्रधानमन्त्री नरेंद्र मोदी गतदिने एव नवारायपुरस्य अटलनगरे स्थिते श्री सत्यसाई संजीवनी इत्येतस्मिन् चिकित्सालये स्थापितानां भगवतः श्री सत्यसाई बाबावर्यस्य प्रतिमायां पुष्पाञ्जलिम् अर्पितवान्। अत्रान्तरे प्रधानमन्त्री मोदी जीवन का उपहार इत्येतस्य कार्यक्रमस्य अन्तर्गतं सफलतापूर्वकं हृदयरोगाणाम् उपचारं प्राप्तवद्भ्यः बालेभ्यः प्रमाणपत्राणि प्रदत्तवान्।
राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य प्रभृति उत्तराखण्डराज्यस्य यात्रायां गच्छेत्। तत्र हि असौ अद्य हरिद्वारस्थितस्य पतञ्जलि विश्वविद्यालयस्य द्वितीये दीक्षान्तसमारोहे सम्मिलिता भवेत्। तत्रैव श्वः राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या उत्तराखण्डराज्यस्य रजतजयन्त्यवसरे देहरादूननगरे उत्तराखण्डविधानसभां सम्बोधयेत्। एतेन सहैव अस्मिन्नेव दिवसे राष्ट्रपतिवर्या नैनीतालस्थितस्य राजभवनस्य स्थापनायाः 25+100तमे वर्षसम्पूर्त्यवसरे आयोजयिष्यमाणे समारोहे सम्मिलिता भवेत्। राष्ट्रपतिवर्यायाः कैचीधाम स्थितस्य नीमकरौली बाबा आश्रमस्थलस्य दर्शनेन सममेव कुमाऊं विश्वविद्यालयस्य दीक्षान्तसमारोहे अपि उपस्थितेः कार्यक्रमः अस्ति। भारतीयान्तरिक्षानुसन्धानसङ्घटनम् अद्य सायं 6:20 देशस्य सर्वाधिकभारयुतस्य CMS-03 इत्याख्यस्य सञ्चारोपग्रहस्य प्रक्षेपणं कुर्यात्। इदं हि प्रक्षेपणकार्यम् आन्ध्रप्रदेशस्य श्रीहरिकोटास्थितात् सतीश धवनान्तरिक्षकेन्द्रात् भवेत्। तावत् इसरो इत्येतेन संघटनेन संसूचितं यत् अयम् उपग्रहः भारतीयभूभागं समेत्य सामुद्रिकक्षेत्रे अपि विस्तृताः सेवाः प्रदास्यति इति। क्रिकेट वार्तायां भारत दक्षिणाफ्रीका दलयोः मध्ये ICC महिला क्रिकेट विश्वकप इत्येतस्याः प्रतियोगितायाः निर्णायकस्पर्धा अद्य नवी मुम्बई इत्येतस्य DY पाटिल क्रीडाङ्गणे आयोजिता स्यात्। प्रतियोगितायां भारतीयदलस्य प्रयासः स्पर्धाविजयस्य भवेत्। एतेन सममेव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।